हरिः ओम्। अथ चतुर्थस्कन्धे नवमोऽध्यायः। मैत्रेयी उवाच त एवमुत्सन्नभयावुरुक्रमे कृदावनामाः प्रयुस्त्रिदुष्टपं सहस्रशीर्षापि ततो गरुत्मता मधोर्वनं वृद्ध्यदिदृक्षया गतः स वैधिया योगविपाकतीव्रया हृद्भत्पद्मकोशे स्फुरितं थडिप्रपं तिरोहितं सहसैवोपलक्षय बहिः स्थितं तदवस्थं तद्दर्शनेनाघतसात्वसः शिताववन्दताङ्गं विनमय्य दण्डवत् दृग्भ्यां प्रपश्यन् प्रवीभन्निवार्भग शुम्भन्निवासेन भुजैरिवाश्लिषन् सतं विवक्षन्तं मदद्विदं हरिः ज्ञात्वा स सर्वस्य च हृत्यवस्थितः कृताञ्जलिं ब्रह्ममयेन कम्बुना पस्पर्शभालं कृपया कपोले स वै तथैव प्रतिपादिदां गिरं दैवीं परिज्ञात परात्मनिर्णयः तं भक्तिभावोऽभ्यगृणाद परिश्रुतोरुश्रवसं ध्रुवक्षितिः ध्रुव उवाच यो अन्धप्रविश्य मम वाच इमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वदाम्ना अन्यांशहस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यं एकस्त्वमेव भगवन् इदमात्मशक्त्या मायाख्योरुगुणया महदात्यशेषं सृष्ट्वानुविश्य पुरुषस्तदसद्गुणेषु नानेव दारुषु विभावसु स्वहद्विभासि तद्धत्तया वयुनयेतमचष्टविश्वं सुप्तप्रबुद्ध इव नाथ भवत्प्रपन्नः तस्याभवर्ग्यशरणं तव पादमूलं विस्मर्यते कृतविदा कथमार्तबन्धो नूनं विमुष्टमदयस्तव मायया ते ये त्वां भवाप्यय विमोक्षणमन्य हेतोः अर्चन्ति कल्पकतरुं गुणपोपभोग्यम् इच्छन्ति यत्स्पर्शजं निरयेऽपि नॄणां या निर्वृतिस्तनुभृतां तव पादपद्म ध्यानात् भवज्जनकथा श्रवणेन वा स्यात् सा ब्रह्मणि स्वमहिन्मन्यपि नाद मा भूत् किं त्वन्तकाशिलुलितात् पततां विमानात् भक्तिं मुहुः प्रवहतां त्वयि मे प्रसङ्गो भूयातनन्दमहताम् अमलाशयानां येनाञ्जसोल्बनमुरुव्यसनं भवाप्तिं नेष्ये भवद्गुणकथामृतपानमत्तः तेन स्मरन्ति अधितरां प्रियमीशमत्यं ये चान्वद सुदसुहृत् गृहवित्तदाराः ये त्वब्जनाभवदीय पतारविन्तः सौखन्त्यलुप्त हृदयेषु कृतप्रसङ्गाः तिर्यङ्नकद्विजसरीसृपदेवदैत्य मर्त्यादिभिः परिचितं सदसद्विशेषं रूपं स्तविष्टमजते महदात्यनेकं नाथः परं परमवेद्मि न यत्र वादः कल्पान्तये ददखिलं जठरेण गृह्णन् शेते पुमान् स्वदृकनन्तसहस्तदङ्गे यन्नाभिसिन्धुरुह काञ्चन लोकपद्मगर्भे द्युमान् भगवते प्रणतोऽस्मि तस्मै त्वं नित्यमुक्तपरिशुद्धविभुक्त आत्मा कोढस्थादिपुरुषो भगवान् त्रिधीशः यद्बुद्ध्यवस्थितिमकण्ठितया स्वदृष्ट्या दृष्टास्ति धावमधिको
स्थिधावधिमखो व्यतिरिक्त आसे यस्मिन् विरुद्धगतयो हि अनिशं पदन्ते विद्यादयो विविधशक्त्यानुपूर्व्यात् तद्ब्रह्म विश्वभवमेकम् अनन्तमाद्यम् आनन्तमात्रमविकारम् अहं प्रपद्ये सत्याशिषो हि भगवान् भगवन् तव पादपद्मम् आशेस्तदानुभजतः पुरुषार्थमूर्तेः अभ्येवमर्य भगवान् परिपादिदीनान् वाशेव वत्सगमनुग्रहकादरोऽस्मान्। मैत्रेय उवाच अदाभिष्टुदयेवं वै सत्सङ्कल्पेन धीमता वृद्ध्यानुरुक्तो भगवान् प्रतिनन्त्येदमब्रवीत्। श्रीभगवानुवाच वेदाहं ते व्यवसितं हृदि राजन्यबालक तत्प्रयच्छामि भद्रं ते दुरापमपि सुवृतः नान्यैरतिष्ठितं भद्र यद्राजिष्णु ध्रुवक्षिति यत्र ग्रहक्षताराणां ज्योतिषां चक्रमाहितं मेढ्यां घोचक्रवत्स्तास्नो परस्तात् कल्पवासिनां धर्मोऽग्निः कश्यपशुक्रो मुनयो ये मनौकसः चरन्ति दक्षिणीकृत्य भ्रमन्तो यत्सतारकाः प्रसीदेतु वनं पित्रा दत्त्वा गां धर्मसंशयः षट्त्रिंशत्वर्षसाहस्रं रक्षिताव्याहदेन्द्रियः त्वद्भ्रातर्युद्धमे नष्टे मृगयायां तु तन्मनाः अन्वेषन्ति वनं माता धावाग्निं सा प्रवेक्ष्यति इष्ट्वामां यज्ञहृदयं यज्ञैः पुष्कलदक्षिणैः भुक्त्वा चेहाशिषः सद्या अन्ते मां संस्मरिष्यसि तदो गन्धासि मत्सानं सर्वलोकनमस्कृतम् उपरिष्टात् ऋषिभ्यस्त्वं यतो नावर्तते गतः। मैत्रेय उवाच इत्यच्युतः स भगवान् आदिदिश्यात्मनः पतं बालस्य पश्यतो धाम स्वमघात् गरुडत्वचः सोऽपि सङ्कल्पजं विष्णोः पादसेवोपसादितं प्राप्य सङ्कल्पनिर्वाणं नादिप्रीतोऽभ्यगात् पुरं विदुरोवाच सुदुर्लभं यत्परमं पदं हरेः माया विनस्तच्चरणार्चनार्जितं लब्ध्वाप्य सिद्धार्थमिवैकजन्मना कथं स्वमात्मानम् अन्यदार्थवित्। मैत्रेय उवाच माधुः सपत्न्या वाग्बाणैः हृदि विद्धस्तु तान् स्मरन् नैचन् मुक्तिपदेर्मुक्तिं तस्मात्तापमुपेयिवान्। ध्रुवोवाच समाधिना नैकभवेन यत्पदं विदुः सनन्दादय ऊर्ध्वरैदसः मासैरहं षड्भिरमुष्यपादयोः छायामुपेत्यापगतः प्रतङ्मदिः अहो वद ममानाद्म्यं मन्दभाग्यस्य पश्यत भवच्छितः पादमूलं गत्वा याचे यदन्तवत् मदिर्विदूषिता देवैः पदद्भिरसहिष्णुभिः यो नारदवचस्तत्यं नाग्राहिषमत्सत्तमः दैवी मायामुपाश्रित्य प्रसक्तैव भिन्नदृक् तप्ये द्वितीयेऽप्यसति भ्रातृभ्रातृव्यहृजा मयैतत् प्रार्थितं व्यर्थं चिकित्सेव गदायुषी प्रसाद्य जगदात्मानं तपसा दुष्प्रसादनं भवच्चिदमया चेहं भवं भाग्यविवर्जितः स्वाराज्यं यच्छतो मौढ्यात् मानो मे भिक्षितो वद ईश्वराशीन पुण्येन फलीघारानिवादनः। मैत्रेय उवाच न वै मुकुन्दस्य पदारविन्दयो रजोजुषस्ताद भवादृशा जनाः वाञ्छन्ति तत्तास्मर्ते अर्थमात्मनो यदृच्छया लब्धमनः समृद्धयः आत्मजमायान्थं सम्परेते यदागतं राजान श्रद्धदे भद्रस्य कुतो मम श्रद्धाय वाक्यं देवर्षेः हर्षवेगेन दर्शितः वार्ताहर्तुर्दिप्रीतो हारं प्राधान् महाधनं सदश्वं रथमारुह्य कार्तस्व परिष्कृतं ब्राह्मणैः कुलवृत्तैश्च पर्यस्तो अमात्यबन्धुभिः शङ्खदुन्दुभिनादेन ब्रह्मघोषेण वेणुभिः निश्चक्राम पुरातूर्णम् आत्मजाभीक्षणोत्सुकः सुनीतिः सुरुचिश्चास्य महिष्यौ रुक्मभूषिते आरुह्य शिबिकां सार्धम् उत्थमेनाभिजग्मधुः
तं दृष्ट्वो भवनाप्याश आयान्तं तरसारदात् अवरुह्य नृपस्तूर्णमासाद्य प्रेमविह्वलः परिरेपे अङ्गजं दोर्भ्यां दीर्घोत्कण्ठमनः श्वसन् विश्वक्सेनाङ्घ्रि संस्पर्श हदाशेषागबन्धनम् अदा जिघ्रन्मुहुर्मूर्ध्नि शीतनयनवारिभिः स्नापयामास तनयं जादोद्धाम मनोरथः अभिवन्द्यपितुः पाथौ आशीर्भिश्चापि मन्त्रितः ननाम मातरो शेष्णा सत्कृतः सज्जनाग्रणीः सुरुचिस्तं समुत्थाप्य पादावनदमार्पकं परिष्वज्याः जीवेति बाष्पगद्गदया गिरा यस्य प्रसन्नो भगवान् गुणैर्मैत्र्यादिभिर्हरिः तस्मै नमन्ति भूतानि नमापैव स्वयम् उत्तमश्च ध्रुवश्च भावन्योन्यं प्रेम विह्वल अंगसंगात्पुलग वस्रौगं मुहुरुतुः सुनीद्रस्य जननी प्राणेप्योऽपि प्रियं सुतम् उपगुह्य जहावादिं तदङ्गस्पर्शनिर्वृता पयःस्तनाभ्यां शुश्रावनेत्रजैः सलिलैः शिवैः तदाभिषिच्यमानाभ्यां वीरवीरसुवो महुः तां शशंसुर्जना राज्ञीं दिष्ट्या ते पुत्रार्थिः प्रतिलब्धश्चिरं नष्टो रक्षिता मण्डलम्बोः अभ्यर्चितस्त्वया नूनं भगवान् प्रणदार्थिः यदनुयायिनो धीर मृत्युं जिख्युः सुतुर्जयं लाल्यमानं जनैरेवं ध्रुवं सभ्राध्रं नृपः आरोप्य गरणिं हृष्टः सूयमानो अविशत्पुरं तत्र तत्रोपसंकृप्तैः लसन्मकरतोरणैः सवृन्दैः कदलीस्तम्भैः पूगपोदैश्च तत्विदैः चोदपल्लववाससृङ्मुग्धाम विलम्बिभिः अपस्कृतं प्रतिद्वारं पांकुम्भैः सदीपकैः प्राकारैर्गोपुरगारैः शादकुम्भपरिच्छदैः सर्वतोऽलङ्कृतं श्रीमते विमानशिखरत्युभिः मृष्टचत्वरध्याट्टमार्गं चन्दनचर्चितं लाजाक्षदैः पुष्पफलैः तण्डुलैर्बलिभिर्युथं ध्रुवाय पदि दृष्टाय तत्र तत्र पुरश्रियः सिद्धार्थाक्षदद्यम्बो दूर्वा पुष्पफलानि च उपजगृः प्रज्ञान वात्सल्यादाशिषः सती शृण्वन् तद्वल्गुगीतानि प्राविशद्भवनं पितुः महामनिविव्रातमये स तस्मिन् भवनोत्तमे लालितो नितरां पित्राण्यवसत् दिवि देववत् भयप्येनिभाशय्या धान्ता रुक्मपरिच्छदाः आसनानि महार्हानि यत्र रुक्म उपस्कराः यत्र स्फटिककोट्येषु महामारकतेषु च मणिप्रदीभा अभान्ति ललना रत्नसंयुधाः उद्यानानि च रम्यानि विचित्रैरमरद्रुमैः कूजद्विहङ्गमिदनैर्गायन्मत्तमधुव्रतैः वाप्यो वैधूर्यसोपानाः पद्मोत्पलकुमुद्वदीः हंसकारण्डवकुलैर्जुष्टाश्चक्राह्वसारसैः उत्थानपादो राजश्री प्रभावं तनयशतं श्रुत्वा दृष्ट्वाद्भुतमं प्रभेति विस्मयं परं वीक्षोडवयसं तं च प्रकृतीनां च सम्मतम् अनुरक्तप्रजं राजा ध्रुवं चक्रे भुवपतिम् आत्मानं च प्रवयसम् आकलय्य विशाम्पतिः वनं विरक्तप्रातिष्ठत् विमृशन्नात्मनो गतिं श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवन स्मरणं गोविंद गोविंद। सद्गुरु महाराज की जय।